I am Dr. Raghuveer. My PR number is 1619106. Om Sri Paramatme Namaha. Srimad Bhagavad Gita अथ द्वादशोऽध्यायः एवं सतयुक्ताये भक्तस्वं परिउपासते ये चप्याक्षरमव्यक्तं तेषां ये योगविट्टामः मय्यावेश्यो मनो ये मान् नित्ययुक्ता उपासते श्रद्धाय परोपेतस्ते मे युक्ततमा मातः ये त्वक्षाक्षरमनिर्द्वेषम् अव्यक्तं परिउपासते सर्वत्र गमचिन्तं च कूटस्थमचलं ध्रुवं सन्निययेन्द्रग्रामं सर्वत्र समाबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूताहिते रताः क्लेशोदिक्तरस्य तेषाम् अव्यक्तसक्तचेतसम् अव्यक्त हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्परः अनन्येव नैव योगेन मान्द्यायन्त उपासते तेषाम् अहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चरित् पार्थ मय्यावेशितचेतसां मय्या मन आदस्व मयि बुद्धिं निवेश्यासि मय्येव अत ऊर्ध्वं न संशयाः अत चित्तं समाधत्तं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तं धनञ्जया अभ्यासेभ्य समर्थोऽसि मत्कर्मो परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धमवाप्स्यसि आतिथ्यदप्यसो शक्तोऽसि कर्तुं मद्गमो स्थिरः सर्वकर्मफलत्यागं ततः कुरु यतत्मावन् श्रेयो हि ज्ञानाभ्यासाच् ज्ञानं ध्यानौ विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागशान्तिरनन्तरम् आद्वेष्ट सर्वभूतानां मैत्रः करुण एवं च निर्ममो निरङ्कारस् समदुःखसुखक्षमी सन्तुष्टः सततयोगी यथात्मदृढनिश्चयः मय्यार्पितमनोबुद्धिर्यो मद्भक्तिः समे प्रियः यस्मान्नो द्विजायते लोको लोकान्नो द्विजायते च याः हर्षमर्षभयो द्विगैर्मुक्ताय समे प्रियः स च मे प्रियः अनापेक्ष शुचिर्दक्ष उदासीनो गतव्यवदा सर्वरम्भा परित्यागी यो मद्भक्तिः समे प्रियः यो न हृष्यति न दुष्यति न शोषति न काङ्क्षति शुभ अशुभ परित्यागी भक्तमान्यः समे प्रियः समशत्रौ च मित्रे च तत मन उपमानो यः शीतोष्ण सुख दुःखेषु समः संगविवर्जितः तुल्यानिन्द स्तुतिर्मौनी संतुष्टो येन केनचित् अनिकेते स्थिरमतिर् भक्तिमान् वे प्रियो नरः ये तु धर्म्यं रतमिदै यथोक्तं पर्युपासते श्रद्धाधन मत्परमा भक्तोस्तीव मे प्रियः ओम तत्सदि श्रीमद्भगवद्गीतास्तु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्ण अर्जुन संवादे भक्तियोगो नाम द्वादशाध्यायः ओम श्रीकृष्णार्पणमस्तु। थैंक यू।